श्रीमद्भगवद्गीता द्वितीयोऽध्यायः विषया विनिवर्तन्ते निराहारस्य देहिनः रसवरजं रसोऽप्यस्य परं दृष्ट्वा निवर्तते विषया विनिवर्तन्ते निराहारस्य देहिनः रसवरजं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञाप्रतिष्ठिता तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञाप्रतिष्ठिता ध्यायतो विषयान्पुंसः सङ्गस्ते सूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते ध्यायतो विषयान् पुंसः सङ्गस्ते सूपजायते